विष्णु द्वितीये प्रारब्धे श्री श्वेतवाराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशत्तमे कलियुगे कलिप्रथमतमे भारतवर्षे भरतखण्डे आजातैकदेशान्तर्गतः बुखारुमण्डलान्तर्गतः आसालतः निवासयस्थाने मासानां महाश्रुतमे पुण्यपवित्रमासे वैशाखमासे शुक्लपक्षे तृतीयायां आद्यादिने पंडितवासरे सूर्य उत्तरायणे चंद्रदक्षिणायणे देवगुरुशेषेषु सत्सु ग्रामगण विशेषण विशेषतायां शिव पुण्यतिथौ अपना नाम गोत्र ले लेंगे सर्व विप्रह जनानां कल्याणार्थे जस्य कृते विद्या बुद्धि ऐश्वर्य लक्ष्मी फल प्राप्ति कामनाया दैहिक भौतिक आध्यात्मिक सांसारिक त्रिताप दोष शमनार्थम जतोपचारे श्री परशुराम जन्म उत्सव कर्म निमित्तार्थे सुंदरकांड पाठ श्रवण कर्तुं तत्कालो आत्मकं कर्माहं गणेश गौरी पूजन क्रमाहं संकल्प महं करिष्ये। जाग्रतादहोरमुदैतदेवं तदसुखस्या तथवेदिनुरङ्गमं ज्योतिघं ज्योतिरेखं तन्मे मणः शिवसङ्कल्पमस्तु। ॐ मणः ज्योतिर्जगतामाचस्य बृहस्पति जज्ञकंसमिमं दधातु विश्वे देवासहमाद्यन्तामप्रथिता। हाथ में फूल लेकर के जो है गणेश गौरी सभी देवता देवी का ध्यान करेंगे। ओम गणानां त्वा गणपति प्रियाणां त्वा प्रियपतिगं हवामहे निधीनां त्वा निधिपतिगं हवामहे तसो ममया त्वं दासिगवरमहाम्बे अम्बिके अम्बालिके नमानय कष्टनः ससवका सुभद्रिका कम्पेलमाभिमा। ॐ शान्ताकारं भुजगशयनं पद्मनाभसुरेशं विश्वाधारं जगत्सदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं ज्योतिर्ध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथं वन्दे देवं मापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पणगभूषणं मृगधरं वन्दे च पशुनापतिं वन्दे सूर्यशशाङ्कमहनिनयनं वन्दे मुकुन्दं प्रियं वन्दे भक्तजनाश्रियं च वरदं वन्दे शिवं शङ्करं। जयन्ती मंगलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमस्ते। कृष्णेन रजसा प्रथमानमृतं मृतं हिरण्येन सविता रथेन देवो याति भुवनानि पश्यनाः ब्रह्मा मुरारी त्रिपुरं जगारी भानु गुरु च शुक्र शनि राहु केतव सर्वे ग्रहा शान्ति प्रदा भवन्ति। ध्यानार्थे समर्पयामि पंचायतन देवताभ्यो नमः। चार बार जल गिरा देंगे। पाद्योपाद्यं हस्तेर्घां मुखे आचमन्यं सर्वांग स्नानं समर्पयामि। पंचायतन देवताभ्यो गन्धद्वारा दुराधर्षां कृष्ण विश्वेश्वर भूतानां शान्तिभूपहवे त्र्यम्मा गन्धं समर्पयामि सिन्दूरं समर्पयामि। पंचायतन देवताभ्यो नमः। प्रदक्षधूपं दीपम् अहं चन्द्रमा मनसजातचक्षो नैवेद्यमुचादनं वहाँ पर नैवेद्यं समर्पयामि। श्री पंचायतन देवताभ्यो नमः। नैवेद्यार्थे पुंगी फलं तापनं दक्षिणाद्रवं समर्पयामि। पुनर्याचमन्यं जलं समर्पयामि। श्री पंचायतन देवताभ्यो नमो नमः। हाथ में फूल दे देंगे। ओम जगेन जगमह जगदेवाय धर्माय प्रथमाय संज्ञाते हनागम महिमान ससंतय पूर्वे साध्याः ससंति देवाः। हाथ में फूल लेकर के जो है भगवान परशुराम जी का, राम जी का, हनुमान जी का ध्यान करें। हाथ में फूल ले लीजिए। ओम नमस्तु रामाय सलक्ष्मणाय जनकात्मजाय नमस्ते रुद्राय मानिलाय नमस्तु चन्द्राकरोग्रणेभ्यः अतुलित बलधामं हेमशैलाभदेहं धनुजवनकृशानुज्ञानिनां सकलगुणनिधानं भादराणामधीशं रघुपतिप्रियभक्तं गजातं नमामि। ध्यानार्थे समर्पयामि। ओम रामचंद्राय नमः, हनुमते नमः, परशुराम देवताभ्यो नमः। सब पर जल गिरा देंगे। ओम सहस्रिघा भूमिघा सहस्राक्ष सहस्रपाद सा भूमिकों सर्वतः यशपृथ्वाः तिष्ठते दशाङ्गुलं मा पुरुषाय भेद जदभाव्यं जदभूतं उतामते त्वसाणो जदञ्जनातिरोहति एतावानसमहिमातु जाज्यं च पुरुषा पादो स्वेहां स्वभूतानि त्रिपादस्यामृतं देवं त्रिपाददुहृदयपुरुषा पादो स्वेहा भवतु नं ततः विधं विक्रमात् शासनस्नेयवेतको विराड जायत विराजो यदि पुरुषा स जातो तत्यारिष्टपश्चात् भूमिमथ पुरा तस्मादज्ञातसंवतं त्रिगदाज्यं पशुस्ते चक्रवायभ्य नारायणाय ग्रामस्य तटजज्ञमर्हेति प्रोक्षं पूर्वं जातमग्रतः ते देवाय साध्याय ऋखयचारमुखं व्याकल्पेन्नां मुखण्डिमस्यासिदकम्बाह किमुरुपादाउचेता ब्राह्मस्य मखमासे बाहुराजन्यः कृता उरुतदयदवश्य पदभ्यां सुदृढो यजायत चन्द्रमा मनसो जात चक्षो सृजो यजायत श्रोत्रावायुषप्राणसमुखादग्नेरजायत। ओम नाभ्यायासिदन्तरिक्षगोक्षेष्ठ ओम चन्द्रमा मनसो जात चक्षो सृजो यजायत श्रोत्रावायुषप्राणसमुखादग्नेरजायत। प्रदक्षधूपं द्वैतं दशामि हस्ते प्रक्षालनं हाथ को शुद्धिकरण करने नैवेद्यम ओम नाभ्यायासिदन्तरिक्षगोक्षेष्ठोऽद्य समवर्तदा पदभ्यां भदसाः श्रोत्रा तथा लोकान्यकृम्यन्ना नैवेद्यान्ते पुण्यफलां ताम्बूलानि दक्षिणादं कुछ पैसा चाहिए। हिरण्यगर्भासमवर्तनाग्रे भूतश्च जातः पतिरेकया शीर्षदाधारे पृथिव्यां हरिखा विद्मा पुण्यफलं ताम्बूलं दक्षिणाद्रवं समर्पयामि। श्री रामचंद्राय नमः, हनुमते नमः, परशुरामाय नमो नमः। हाथ में फूल लेकर के भी ध्यान करेंगे। ओम शशांक चक्रं चक्रीटकुण्डलं सपीतभस्तं सरसीर्वेशयं सारवक्षस्तरकस्तुभं नमामि विष्णुं श्रीशां चतुर्भुजां भवनतनय संकटहरणं मङ्गलमूर्तिरो रामलखन सीता सेता हृदय बसहसुरो। मंत्र पुष्पांजलि समर्पयामि। सर्वाय देवताभ्यो नमः। हाथ में फूल अच्छत लीजिएगा। पुस्तक का पूजा। ओम शुक्लां ब्रह्म विचार सार परमा माध्यम जगत व्यापने वीणा पुस्तक धारणं धैर्यं जाढ्यगन्धकारापहं हस्ते यशपातिकमालिकं विदधति पद्मासने संशयिता वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदानसारदां। ओम देव्यासाय नमः, सरस्वती नमो नमः। वेदव्यासाय नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवा महेश्वरा गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। यः गच्छाय तिष्ठा बालचन्द्राय नमो नमः।